अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्ने अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं तुष्टारभूतपूषणं भगम् अहं दधामि द्रवीणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमनी वसूनां चिकितुषी प्रथमा यज्ञानां तां मा देवा व्यदधः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीं मयासो अन्नमत्ययो विपश्याति यः प्राणीति य ईं शृणोत्युक्तम् अमन्तभूमान्त उपक्षियन्ति श्रुधिः श्रुतः श्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्त उग्रं